ॐ श्री गणेशाय नमः। पंचदेवता स्तोत्रम्। गणेश विष्णु सूर्येश दुर्गाख्यं देव पंचकं वंदे विशुद्ध मनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पंचदेवान् नमस्कृतान् वंदे विशुद्ध भावेने साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णु शंभु शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हैरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शंकर हैरम्ब विष्णु सूर्यान् नमाम्यहम्। नित्यानंद संदोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनुं देवान् सेवावश्यान् कृपावतः शंकरेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्य विष्णु शिवा शंभु विघ्नराजा विदांसुरान् एकरूपान् सदा वन्दे सुखसंदोह सिद्धये। हरौ हरे तीक्ष्ण करे गणेशे सक्तौ न भेदो जगदादिहेतुषु। अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया। श्री पंचदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देव पंचकं वंदे विशुद्ध मनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पंचदेवान् नमस्कृतान् वंदे विशुद्ध भावेने साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णु शंभु शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हैरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शंकर हैरम्ब विष्णु सूर्यान् नमाम्यहम्। नित्यानंद संदोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनुं देवान् सेवावश्यान् कृपावतः शंकरेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्य विष्णु शिवा शंभु विघ्नराजा विदांसुरान् एकरूपान् सदा वन्दे सुखसंदोह सिद्धये। हरौ हरे तीक्ष्ण करे गणेशे सक्तौ न भेदो जगदादिहेतुषु। अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया। श्री पंचदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देव पंचकं वंदे विशुद्ध मनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पंचदेवान् नमस्कृतान् वंदे विशुद्ध भावेने साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णु शंभु शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हैरम्बान् प्रणमाम्यहम्।
दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्करहेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यां कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाविदान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्करहेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यां कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाविदान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्करहेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यां कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाविदान् सुरान्
एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हैरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हैरम्बा विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यां कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भु विघ्नराजाविदान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हैरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हैरम्बा विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यां कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भु विघ्नराजाविदान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान्
नमस्कार्यान् महौजसः विष्णुशम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हैरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हैरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भु विघ्नराजाविदान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हैरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हैरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भु विघ्नराजाविदान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हैरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हैरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्
सूर्यविष्णुशिवा शम्भो विघ्नराजाविदान्सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यां कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाविदान्सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यां कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाविदान्सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतान्
कल्याणदायिनो देवान् नमस्कारयान् महौजसः विष्णुशम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हैरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हैरम्बा विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भु विघ्नराजाविदान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कारयान् महौजसः विष्णुशम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हैरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हैरम्बा विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भु विघ्नराजाविदान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कारयान् महौजसः विष्णुशम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हैरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हैरम्बा विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यान् कृपावतः
शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाविधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानु भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हैरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हैरम्बा विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यां कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाविधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानु भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हैरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हैरम्बा विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यां कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाविधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानु भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान्
वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतां कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हैरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हैरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यां कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाविधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे सक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतां कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हैरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हैरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यां कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाविधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे सक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतां कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हैरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हैरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान्
सेवावश्यां कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यां नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाविधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे सक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यां कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाविधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे सक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् सेवावश्यां कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाविधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे सक्तौ न भेदो जगदादिहेतुषु अधः पतत्येषु विदां दधानो भासन्त एवं मुनयोचितास्त्रया श्रीपञ्चदेवार्पणमस्तु।